प्रभु नंद कुमारो में स्वामिनी वृषभानुजा। कृतार्थोऽहं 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 न संशय। ॐ नमो भगवते वासुदेवाय। तृतीय स्कंदः एकत्रिंशोऽध्यायः। श्रीभगवानुवाच कर्मणा दैव नेत्रेण जन्तुर्देहोपपत्तये स्त्रियः प्रविष्ट उदरं पुंसोरेतः कणाश्रयः। कललं त्वेकरात्रेण पञ्चरात्रेण बुद्बुदं दशाहेन तु करकन्धुः पेष्यण्डं वा ततः परम्। माशेन तु शिरो द्वाभ्यां वाभ्यङ्ग्राध्यङ्गविग्रह नखलोमास्ति चर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः। चतुर्विधातवः सप्त पञ्चभिः क्षुत्रडोद्भवः षड्भिर्जरायुडावीतः कुच्छौ भ्राम्यति दक्षिणे। मातुर्जग्धान्नपानाद्यैरेदद्दातुरसम्मते शेते बिड्मूत्रयोर्गर्ते स जन्तुर्जन्तुसम्भवे। क्रमभिः क्षतशर्वाङ्ग शौकुर्मार्यात् प्रतेक्षणम् मूर्च्छामाप्नोत्यरोक्लेशस्तत्रत्यहि क्षुदितैर्मुहुः। कटुतीक्ष्णोष्णलवण रुक्षाम्लादिभिरुल्बलैः मात्रभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः। उल्बेन संवृतस्तस्मिन् नन्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुच्छौ भुग्नपृष्ठशिरोधरः। अकल्पस्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्देवात् कर्मजन्मशतोद्भवम् स्मरन् दीर्घमनुच्छ्वासं शर्म किं नाम विन्दते। आरभ्य सप्तमान् मासान् लब्धबोधोऽप्यवेपितः नैकत्रास्ते सूतिवातैर्विष्टा भूरिव सोदरः। नाथमानऋषिर्भीतः सप्तवध्रिकृताञ्जलिः स्तुवीततं विक्लवया वाचा येनोदरेऽर्पितः। जन्तुरुवाच तस्योपसन्नमवितुं जगदेच्छयात्त नानातनुर्भुवि चरणारविन्दं सोऽहं व्रजामि शरणं यकुतो भयं मे येनेदृशी गतिरदर्शशतोऽनुरूपा। यस्त्वत्र बद्ध इव कर्मभिराव्रतात्मा
भूतेन्द्रियाशयमयी मवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोध मातप्यमान हृदये वशितं नमामि। यः पञ्चभूतरचिते रहितः शरीरे छन्नो यथेन्द्रियगुणार्थचिदात्मकोऽहम् तेनाभिकुण्ठमहिमानमृषिं तमेनं वन्दे परं प्रकृतिपुरुषयोः पुमांसम्। यन्माययोर्गुणकर्मनिबन्धनेऽस्मिन् संसारिके पथि चरन्स्तदवेश्रमेण नष्टस्मृति पुनरयं प्रवणितलोकं युक्त्या कया महदनुग्रहमन्तरेण। ज्ञानं यदेतददधात् कतमः स देवः त्रैकालिकं स्थिरचरे स्वनुवर्तितांशः तं जीवकर्मपदभिः मनुवर्तमानास्तापत्रयोपशमनाय वयं भजेम। दैन्यदेहविवरे जठराग्निसास्रक् बिडमूत्रकूपपतितो भ्रशतप्तदेह इच्छन्नितो विवशितुं गळयन् श्वमाशान् निर्वास्यते कृपणधीर्भगवन् कदा नु। येनेदृशीं गतिमशौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात्। पश्यत्ययं धिषणया ननु सप्तवद्भिः शारीरके दमशरीर्यपरः स्वदेहे यत्स्रष्टयाशं तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतं सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भान्ननिर्जिगमिषे बहिरन्धकूपे यत्रोपयातमपुपसर्पति देवमाया मिथ्यामतिर्यदनुसंसृतिचक्रमेतत्। तस्मादहं विगतविक्लवोद्धरिष्य आत्मानमाशुतमसः सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रं मामे भविष्यदुपसादितविष्णुपादः। कपिल उवाच एवं कृतमतिर्गर्भे दशमास्यः स्तुवन् ऋषिः सद्यः क्षिपत्यवाचीनं प्रसूत्यै सूतिमारुतः। तेनावसृष्टः सहसा कृत्वा वाक्षिर आतुरः
विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हत स्मृतिः। पतितो भुव्यसङ्मूत्रे विष्टा भूरिव चेष्टते रोरूयति गते ज्ञाने विपरीतां गतिं गतः। परच्छन्दं न विदुषा पुष्यमाणो जनेन सह अनभिप्रेतमापन्न प्रत्याख्यातुमनीश्वरः। शायितो शुचिपर्यङ्के जन्तुः स्वेदजदूषिते नेशः कण्डूयनेङ्गानाम् आसनोत्थानचेष्टने। तुदन्त्यामत्त्वचं दंशा मशकामत्कुलादयः रुदन्तं विगतज्ञानं क्रमयः क्रमिकं यथा। इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानादिद्धमन्युः सुचार्पितः। सदेहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामेष्वन्ताय चात्मनः। भूतैः पञ्चभिरारब्धे देहे देय्यबुधोषकृत् अहं ममेत्य सद्ग्राहः करोति कुमतिर्मतिम्। तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिं यो नु याति ददत्वक्लेश अविद्या कर्म बन्धनः। यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुस्तमो विशति पूर्ववत्। सत्यं शौचं दया मौनं बुद्धिः श्रीर्यशः क्षमा शमो भगश्चेति यत्सङ्गाध्यातिसंक्षयम्। तेष्वशान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्याच्छोच्चेषु योषित् क्रीडामृगेषु च। न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित् सङ्गाद्यथा पुंसो यथा तत्सङ्गिसङ्गतः। प्रजापतिः स्वां दुहितरं दृष्ट्वा तद्रूपधर्षितः रोहिद्भूतां सोऽन्वधावत् वृक्षरूपी हतत्रपः। तत्सृष्टसृष्टेषु कोऽन्वखण्डितधीपुमान् ऋषिं नारायणमृते योऽसिन्मय्येह मायया। बलं मे पश्य मायायाः स्त्रीमय्या जयिनो दिशां
या करोति पदाक्रान्तान् भ्रूविजृम्भेण केवलम्। संगं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षुः। मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निरयद्वारमस्य। योपयाति शनैर्माया योषिद्देव विनिर्मिता तामीचेतात्मनो मृत्युं तृणैः कूपमिवावृतम्। यं मन्यते पतिं मोहान् मन्मायामृषभायतीं स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यग्रहप्रदम्। तामात्मनो विजानीयात् पत्यपत्यग्रहात्मकं दैवोपसादितं मृत्युं मृगयोर्गायनं यथा। देहेन जीवभूतेन लोकालोकमनो व्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान्। जीवो यस्यानुगो देहो भूतेन्द्रियमनोमयः तन्निरोधोऽस्य मरणम् आविर्भावस्तु संभवः। द्रव्योपलब्धिस्थानस्य द्रव्येच्छायोग्यता यदा तत्पञ्चत्वमहमानाद् उत्पत्तिर्द्रव्यदर्शनम्। यथा क्षणोर्द्रव्यावयवर्दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टृत्वायोग्यतानयोः। तस्मान्न कार्यः सन्त्रासो न कार्पण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गश्चरेदिह। सम्यक् दर्शनया बुद्ध्या योगवैराग्ययोक्तया माया विरचिते लोके चरेण्यस्य कलेवरम्। इति जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने जीवगतिर्नाम एकत्रिंशोत्सवः। श्रीकृष्णार्पणमस्तु। ओम श्री परमात्मने नमः। ओम नमो भगवते वासुदेवाय।